विष्णुवल्लभाय नमहा वो शिवविष्टाय ॐ अम्बिकानाथाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ श्रुतिकण्ठाय नमः ॐ शिवप्रियाय नमः ॐ उग्राय नमः ॐ कपद्दिने नमः ॐ कामारये नमः नमहां अन्धकासुरसूदनाय नमहा वो गङ्गाधराय ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपानिधये

भस्मोदोल विग्रहाय नम वो सामप्रिया नमह वोम सर्वयाय नम वो त्रैमूर्त नमह वोमीश्वराय नमा वो सर्वज्ञाए नमह वो परमात्में नमह वो सोम सूरयाग्निलोचनाय नम वो हविष नमहा वो यज्ञमयाय नम वोम सोमाय नम वो पंचवक्ाए नम वो सदाशिवाय नम वो विश्वेश्वराय नम वो वीरभद्रा नम वोम गणानाथाय नम वो प्रजापत नम वोम हिरण्यतसे नम वोम दृत्म दर्शाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनघाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भर्गाय नमः ॐ गिरिधन्विने नमः ॐ गिरिप्रियाय नमः ॐ कृत्तिवाससे नमः ॐ पुरारातये नमः ॐ भगवते नमः ॐ प्रमथादिपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः म वों चारविक्रमाय नमः वों रुद्राय नमः वों भूतपते नमः वो स्थाणवे नमः वोमहिर्बुध्नाय नमः वों दिगम्बराय नमः अष्टमूर्तये नमः वो अनेकात्मने नमः वों सात्विकाय नमः वो शुद्धविग्रहाय नमः वो शाश्वताय नमः वो खण्डपरशवे नमः वो अजाय नमः वों पाशविमोचनाय नमः वों मृणाय नमः वो पशुपतये नमः वो देवाय नमः वों महादेवाय ನಮಃ ವಂ ಅವ್ಯಯ ನಮಃ ವಂ ಹರೇ ನಮಃ ವಂ ಪೋಷತಂತ ಬಿ ನಮಃ ವಂ ಅವ್ಯಗ್ರಾ ನಮಃ ವಂ ದಕ್ಷಾಧಾರಯ ನಮಃ ವಂ ಹಾಯ ನಮಃ ಭಗನೇತ್ರ ಬಿದೇ ನಮಃ ಓಂ अव्यक्ताय नमः ॐ सहस्राक्षाय नमः ॐ सहस्रपदे नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ तारकाय नमः ॐ परमेश्वराय नमः ॐ एवं श्रीशिवाष्टोत्तरशतदिव्यनामावलिपूजां सम्पूर्णम्